अथ लब्धप्रणाशम्। अथ इदमारभ्यते लब्धप्रणाशम् नाम चतुर्थं तन्त्रं, यस्य अयमादिमहाश्लोकः। समुत्पन्नेषु कार्येषु बुद्धिर्यस्य न हीयते, स एव दुर्गं तरति जलस्थो वानरो यथा। तद्यथा अनुश्रूयते अस्ति कस्मिंश्चित् समुद्रोपकण्ठे महान् जम्बूपादपः सदाफलः, तत्र च रक्तमुखो नाम वानरः प्रतिवसति स्म। तस्य तरोः अधः कदाचित् करालमुखो नाम मकरः समुद्रसलिलात् निष्क्रम्य तीरोपान्ते उपविष्टवान्, ततश्च रक्तमुखेन स प्रोक्तः, भोः भवान् अभ्यागतः अतिथिः, तद्भक्षयतु मया दत्तानि अमृततुल्यानि जम्बूफलानि। उक्तञ्च अपूजितोऽतिथिर्यस्य गृहाद्याति विनिश्वसन् गच्छन्ति विमुखास्तस्य पितृभिः सह देवताः। एवमुक्त्वा तस्मै जम्बूफलानि ददौ, सोऽपि तानि भक्षयित्वा तेन सह चिरं गोष्ठीसुखम् अनुभूय भूयोऽपि स्वभवनम् अगमत्। एवं नित्यमेव तौ वानरमकरौ विविधशास्त्रगोष्ठ्या कालं नयन्तौ सुखेन तिष्ठतः। मकरः भक्षितशेषाणि जम्बूफलानि गृहं गत्वा स्वपत्न्याः प्रयच्छति। अथ अन्यस्मिन् दिवसे तया सापृष्टः, नाथ क्व एवं विधानि अमृतफलानि प्राप्नोषि? सा आह, भद्रे मम अस्ति परमसुहृत् रक्तमुखो नाम वानरः, सः प्रीतिपूर्वम् इमानि फलानि प्रयच्छति। अथ तया अभिहितं, यः सदैव अमृतप्रायाणि ईदृशानि फलानि भक्षयति तस्य हृदयम् अमृतमयं भविष्यति, तद्यदि मया भार्यया ते प्रयोजनं ततः तस्य हृदयं मह्यं प्रयच्छ, येन तद्भक्षयित्वा जरामरणरहिता त्वया सह भोगान् भुनज्मि। सा आह, भद्रे मा मैवं वद, यतः सः प्रतिपन्नः अस्माकं भ्राता, अपरं फलदाता, ततः व्यापादयितुं न शक्यते, तत्यज एनं मिथ्याग्रहम्। उक्तञ्च एकं प्रसूयते माता द्वितीयं वाक् प्रसूयते, वाग्जातमधिकं प्रोचुः सोदर्यादपि बान्धवात्। अथ मकरी आह, त्वया कदाचिदपि मम वचनं नान्यथा कृतं, तन्नूनं सा वानरी भविष्यति, यतः तदनुरागतः सकलमपि दिनं तत्र गमयसि, तत् त्वं ज्ञातः मया सम्यक्। सोऽपि पत्न्याः पादोपसङ्ग्रहं कृत्वा अङ्कोपरि निधाय तस्याः कोपकोटिमापन्नायाः सुदीनम् उवाच, मयि ते पादपतिते किङ्करत्वमुपागते, त्वं प्राणवल्लभे कस्मात् कोपने कोपमेष्यसि? सापि अश्रुपूर्णमुखी तम् उवाच, सार्धं मनोरथशतैस्तव धूर्तकान्ता सैव स्थिता मनसि कृत्रिमभावरम्या, अस्माकमस्ति न कथञ्चिदिहावकाशः तस्मात् कृतं चरणपातविडम्बनाभिः। अपरं सा यदि तव वल्लभा न भवति तत्किं मया भणितोऽपि तां न व्यापादयसि? अथ यदि सा वानरः तत्कः तेन सह तव स्नेहः? तत्किं बहुना? यदि तस्य हृदयं न भक्षयामि तर्हि मया प्रायोपवेशनं कृतं विद्धि। एवं तस्याः तं निश्चयं ज्ञात्वा चिन्ताव्याकुलितहृदयः सः प्रोवाच, अहो साध्विदमुच्यते, वज्रलेपस्य मूर्खस्य नारीणां कर्कटस्य च एको ग्रहस्तु मीनानां नीलीमद्यपयोस्तथा। तत्किं करोमि, कथं समेवध्यो भवति
इति विचिन्त्य वानरपार्श्वम् अगमत्। वानरोऽपि चिरादायान्तं तं सोद्वेगम् अवलोक्य प्रोवाच, भो मित्र, किमद्य चिरवेलया समायातः असि? कस्मात् साह्लादं नालपसि? न च सुभाषितानि पठसि? स आह मित्र, अहं तव भ्रातृजायया निष्ठुरतरैः वाक्यैः अभिहितः यत् भोः कृतघ्न, मामेत्वं स्वमुखं दर्शय। यतस्त्वं प्रतिदिनं मित्रमुपजीवसि, न च तस्य पुनः प्रत्युपकारं गृहदर्शनमात्रेणापि करोषि, तत्ते प्रायश्चित्तमपि नास्ति। उक्तं च ब्रह्माग्ने च सुरापे च चौरे भग्नव्रते षठे निष्कृतिर्विहिता सद्भिः कृतघ्ने नास्ति निष्कृतिः। तत्त्वं मम देवरं गृहीत्वा अद्य गृहमानय, नो चेत् त्वया सह मे परलोके दर्शनम् इति। तदद्य तया सह त्वदर्थे कलहायमानस्य मम इयतीवेला विलग्ना, तदागच्छ मे गृहम्। तव भ्रातृपत्नी द्वारदेशबद्धवन्दनमाला सोत्कण्ठा तिष्ठति। मर्कट आह, भो मित्र, युक्तमभिहितं मद्भ्रातृपत्न्या। उक्तञ्च ददाति प्रतिगृह्णाति गुह्यमाख्याति पृच्छति भुङ्क्ते भोजयते चैव षड्विधं प्रीतिलक्षणम्। परं वयं वानराः, युष्मदीयं च जलान्ते गृहं, तत्कथं शक्यते तत्र गन्तुं? तस्मात् तामपि अत्र आनय, येन प्रणम्य तस्याः आशीर्वादं गृह्णामि। स आह, भो मित्र, अस्ति समुद्रान्तरे सुरम्ये पुलिनप्रदेशे अस्मद्गृहं, तन्मम पृष्ठमारूढः सुखेन अकृतभयः गच्छ। सोऽपि सानन्दमाह, भद्र, यद्येवं तत्किं विलम्ब्यते? त्वर्यताम्, एषोऽहं तव पृष्ठमारूढः। तथानुष्ठिते अगाधे जलधौ गच्छन्तं मकरमालोक्य भयत्रस्तमनाः वानरः प्रोवाच, भ्रातः शनैः शनैः गम्यतां, जलकल्लोलैः प्लाव्यते मे शरीरम्। तदा कर्ण्य मकरः चिन्तयामास, असौ अगाधं जलं प्राप्तः मे वशः सञ्जातः, मत्पृष्ठगतः तिलमात्रमपि चलितुं न शक्नोति। तत्कथयामि अस्य निजाभिप्रायं, येन अभीष्टदेवतास्मरणं करोति। आह च, भ्रातः, त्वं मया वधाय समानीतः भार्यावाक्येन विश्वास्य, तस्मात् स्मर्यताम् अभीष्टदेवता। स आह, भ्रातः, किं मया तस्याः तवापि च अपकृतं, येन मे वधोपायः चिन्तितः? मकर आह, भोः, तस्याः तावत् तव हृदयस्य अमृतमयफलरसास्वादनं मृष्टस्य भक्षणे दोहदः सञ्जातः, तेन एतत् अनुष्ठितम्। प्रत्युत्पन्नमतिः वानरः आह, भद्र, यद्येवं तत्किं त्वया मम तत्रैव न उक्तम्, येन स्वहृदयं जम्बूकोटरे मया यत्सुगुप्तं कृतं तद्भ्रातृपत्न्या अर्पयामि। त्वयाहं शून्यहृदयः अत्र कस्मात् आनीतः? तदा कर्ण्य मकरः सानन्दमाह, भद्र, यद्येवं तदर्पय मे हृदयं, येन सा दुष्टपत्नी तद्भक्षयित्वा अनशनात् उत्तिष्ठति। अहं त्वां तमेव जम्बूपादपं प्रापयामि। एवमुक्त्वा निवर्त्य जम्बूतलम् आगतवान्। वानरोऽपि कथमपि जल्पितविविधदेवतोपचारपूजः तीरम् आसादितवान्। ततश्च तमेव जम्बूपादपम् आरूढः चिन्तयामास, अहो, लब्धाः तावत् प्राणाः, अथवा साध्विदमुच्यते। न विश्वसेद विश्वस्ते विश्वस्तेऽपि न विश्वसेत्
विश्वासाद्भयमुत्पन्नं मूलान्यपि निकृन्तति तन्मम एतदद्य पुनर्जन्मदिनमिव सञ्जातम् इति चिन्तयमानं मकर आह भो मित्र अर्पयतत् हृदयम् अथ विहस्य निर्भर्त्सयन् वानरः तम् आह धिग्धिङ्मूर्ख विश्वासघातक किं कस्यचित् हृदयद्वयं भवति तदाशु गम्यतां जम्बूवृक्षस्य अधस्तात् न भूयोऽपि त्वया अत्र आगन्तव्यम् तत् श्रुत्वा मकरः चिन्तितवान् अहो मया अतिमूढेन किमस्य स्वचित्ताभिप्रायः निवेदितः तद्यदि असौ पुनरपि कथञ्चित् विश्वासं गच्छति तद्भूयोऽपि विश्वासयामि आह च मित्र हास्येन मया ते अभिप्रायः लब्धः तस्याः न किञ्चित् तव हृदयेन प्रयोजनं तदागच्छ अस्मद्गृहं तव भ्रातृपत्नी सोत्कण्ठा वर्तते वानर आह भो दुष्ट गम्यताम् अधुना नाहम् आगमिष्यामि उक्तं च बुभुक्षितः किं न करोति पापं क्षीणा नरा निष्करुणा भवन्ति आख्याहि भद्रे प्रियदर्शनस्य न गङ्गदत्तः पुनरेति कूपम् मकर आह कथमेतत् वानरः गङ्गदत्तप्रियदर्शनसर्पकथां कथयति कस्मिंश्चित् कूपे गङ्गदत्तो नाम मण्डूकराजः वसति स्म दायादैः उद्वेजितः अरघट्टघटिकामारुह्य निष्क्रान्तः अथ तेन चिन्तितं यत् कथं तेषां दायादानां मया प्रत्यपकारः कर्तव्यः उक्तं च आपदि येनापकृतं येन च हसितं दशासु विषमासु अपकृत्य तयोरुभयोः पुनरपि जातं नरं मन्ये एवं चिन्तयन् बिले प्रविशन्तं कृष्णसर्पम् अपश्यत् तं दृष्ट्वा भूयोऽपि अचिन्तयत् यत् एनं तत्र कूपे नीत्वा सकलदायादानाम् उच्छेदनं करोमि उक्तं च शत्रुणा योचयेच्छत्रुं बलिना बलवत्तरं स्वकार्याय यतो न स्यात् काचित् पीडात्र तत्क्षये शत्रुमुन्मूलयेत् प्राज्ञः तीक्ष्णं तीक्ष्णेन शत्रुणा व्यथाकरं सुखार्थाय कण्टकेनेव कण्टकम् एवं स विभाव्य बिलद्वारं गत्वा तमाहूतवान् एह्येहि प्रियदर्शन एहि तत् श्रुत्वा सर्पः चिन्तयामास य एष माम् आह्वयति स स्वजातीयः न भवति यतः नैषा सर्पवाणी अन्येन केनापि सह मम मर्त्यलोके सन्धानं नास्ति तदत्रैव दुर्गे स्थितः तावत् वेद्मि कोऽयं भविष्यति उक्तं च यस्य न ज्ञायते शीलं न कुलं न च संश्रयः न तेन सङ्गतिं कुर्यात् इत्युवाच बृहस्पतिः आह च भोः को भवान् स आह अहं गङ्गदत्तो नाम मण्डूकाधिपतिः त्वत्सकाशे मैत्र्यर्थम् अभ्यागतः तत् श्रुत्वा सर्प आह भोः अश्रद्धेयमेतत् यत् तृणानां वह्निना सह सङ्गमः गङ्गदत्त आह भोः सत्यमेतत् स्वभाववैरी त्वमस्माकं परं परपरिभावात् प्राप्तोऽहं तव सकाशम् उक्तं च सर्वनाशे च सञ्जाते प्राणानामपि संशये अतिशत्रुं प्रणम्यापि रक्षेत् प्राणान्धनानि च सर्प आह कथय कस्मात् ते परिभवः स आह दायादेभ्यः सोऽप्याः क्व ते आश्रयः वाप्यां कूपे तडागे ह्रदे वा तेनोक्तं पाषाणचय निबद्धे कूपे सर्प आह अहो अपादाः वयं
तन्नास्ति तत्र मे प्रवेशः, प्रविष्टस्य च स्थानं नास्ति। यत्र स्थितः तव दायादान् व्यापादयामि तद्गम्यताम्। उक्तं च यच्छक्यं ग्रसितुं पुंसा ग्रस्तं परिणमेच्छयत् हितं च परिणामेयत् तदाद्यं भूतिमिच्छता। गङ्गदत्त आह, भोः समागच्छत्वम्। अहं सुखोपायेन तत्र तव प्रवेशं कारयिष्यामि। तथा तस्य मध्ये जलोपान्ते रम्यतरं कोटरमस्ति। तत्र स्थितः त्वं लीलया दायादान् व्यापादयिष्यसि। तत् श्रुत्वा सर्पः व्यचिन्तयत्, अहं तावत् वृद्धः, कदाचित् कथञ्चित् मूषकमेकं प्राप्नोमि। सुखावहः जीवनोपायः अनेन कुलाङ्गारेण मे दर्शितः। तद्गत्वा तान् मण्डूकान् भक्षयिष्यामि, अथवा साध्विदमुच्यते। यो हि प्राणपरीक्षीणः साहाय परिवर्जितः स हि सर्वसुखोपायां वृत्तिमारचयेत् बुधः। एवं विचिन्त्य तमाह, भोगङ्गदत्त, यद्येवं तदग्रे भव, येन तत्र गच्छावः। गङ्गदत्त आह, भोः प्रियदर्शन, त्वया अस्मत्परिजनः रक्षणीयः। केवलं यानहं दर्शयिष्यामि ते एव भक्षणीयाः। सर्प आह, साम्प्रतं त्वं मे मित्रं जातं, तन्न भेतव्यं। तव वचनेन भक्षणीयाः ते दायादाः। एवमुक्त्वा बिलात् निष्क्रम्य तमालिङ्ग्य च तेनैव सह प्रस्थितः। अथ कूपमासाद्य अरघट्टघटिकामार्गेण सर्पः तेन स्वालयं नीतः। ततश्च गङ्गदत्तेन कृष्णसर्पं कोटरे धृत्वा दर्शिताः ते दायादाः। ते च तेन शनैः शनैः भक्षिताः। अथ मण्डूकाभावे सर्पेण अभिहितं, भद्र निःशेषिताः ते रिपवः। तत्प्रयच्छ अन्यत् मे किञ्चित् भोजनं, यतोऽहं त्वया अत्र आनीतः। गङ्गदत्त आह, भद्र कृतं त्वया मित्रकृत्यं, तत्साम्प्रतम् अनेनैव घटिकायन्त्रमार्गेण गम्यताम्। सर्प आह, भो गङ्गदत्त, न सम्यक् अभिहितं त्वया, कथमहं तत्र गच्छामि? मदीयबिलदुर्गम् अन्येन रुद्धं भविष्यति। तस्मात् अत्रस्थस्य मे मण्डूकम् एकैकं स्ववर्गीयमपि प्रयच्छ, नो चेत् सर्वानपि भक्षयिष्यामि। तत् श्रुत्वा गङ्गदत्तः व्यचिन्तयत्, अहो, किमेतत् मया कृतं सर्पं मानयता? तद्यदि निषेधयिष्यामि तत्सर्वानपि भक्षयिष्यति, अथवा युक्तमुच्यते। यो मित्रं कुरुते शत्रुं वीर्याभ्यधिकमात्मनः, स करोति न सन्देहः स्वयं हि विषभक्षणम्। तत्प्रयच्छामि अस्य एकैकं प्रतिदिनं सुहृदम्। उक्तं च सर्वस्वहरणे शक्तं शत्रुं बुद्धियुता नराः, तोषयन्त्यल्पदानेन वाढवं सागरो यथा। तथा च न स्वल्पस्य कृते भूरि नाशयेत्मतिमान्नरः, एतदेव हि पाण्डित्यं यत्स्वल्पाद्भूरि रक्षणम्। एवं निश्चित्य नित्यमेकैकं तमादिशति। सोपितं भक्षयित्वा तस्य परोक्षे अन्यानपि भक्षयति। अथ अन्यदिने तेन गङ्गदत्तसुतः यमुनादत्तः भक्षितः। तं भक्षितं मत्वा गङ्गदत्तः तारस्वरेण धिग् धिग् इति प्रलापपरः कथञ्चिदपि न विरराम। ततः स्वपत्न्या अभिहितः, किं क्रन्दसि दुराक्रन्द, स्वपक्षक्षयकारक, स्वपक्षस्य क्षये जाते को न स्त्राता भविष्यति। तत् अद्यापि विचिन्त्यताम् आत्मनः निष्क्रमणम्, अस्य वधोपायं च।
अथ गच्छता कालेन सकलमपि मण्डूककुलं भक्षितं केवलमेकः गङ्गदत्तः तिष्ठति। ततः प्रियदर्शनेन भणितं, भो गङ्गदत्त, भुभुक्षितोऽहं, निःशेषिताः सर्वे मण्डूकाः, तद्दीयतां मे किञ्चित् भोजनं, यतोऽहं त्वयात्र आनीतः। स आह, भो मित्र, न त्वयात्र विषये मयि अवस्थिते कापि चिन्ता कार्या, तद्यदि मां प्रेषयसि ततः अन्यकूपस्थानपि मण्डूकान् विश्वास्य अत्रानयामि। स आह, मम तावत्त्वम् अभक्ष्यः भ्रातृस्थाने, यद्येवं करोषि तत्साम्प्रतं पितृस्थाने भवसि, तदेवं क्रियताम्। सोऽपि तदाकर्ण्य अरघट्टघटिकामाश्रित्य कूपात् विनिष्क्रान्तः। प्रियदर्शनोऽपि तदा गमनकाङ्क्ष्य तत्रस्थः प्रतीक्षमाणः तिष्ठति। अथ चिरात् अनागते गङ्गदत्ते प्रियदर्शनः अन्यकोटरनिवासिनीं गोधाम् उवाच, भद्रे, क्रियतां स्तोकं साहाय्यम्। यतः चिरपरिचितः ते गङ्गदत्तः, तद्गत्वा तत्सकाशं मम सन्देशं कथय यत् आगम्यताम् एकाकिना अपि भवता द्रुततरं, यदि अन्ये मण्डूकाः नागच्छन्ति। अहं त्वया विना नात्र वस्तुं शक्नोमि, यद्यहं तव विरुद्धम् आचरामि तन्मम पुण्यं नष्टं भवतु इति। गोधापि गङ्गदत्तं द्रुततरं मन्विष्य, भद्रा गङ्गदत्त, स तव सुहृत् प्रियदर्शनः तव मार्गं समीक्षमाणः तिष्ठति, तत् शीघ्रम् आगम्यताम्। अपरञ्च तेन तव विरुद्धकरणे जन्मसुकृतम् अन्तरे धृतं, तन्निःशङ्खेन मनसा समागम्यताम्। तदा कर्ण्या गङ्गदत्त आह, भुभुक्षितः किं न करोति पापं, क्षीणा नरा निष्करुणा भवन्ति, आख्याहि भद्रे प्रियदर्शनस्य न गङ्गदत्तः पुनरेति कूपम्। एवमुक्त्वा स तां विसर्जयामास। वानर आह, तद्भो दुष्टजलचर, अहमपि गङ्गदत्त इव त्वद्गृहे न कथञ्चिदपि यास्यामि। तत् श्रुत्वा मकरः आह, भो मित्र, नैतद्युज्यते, सर्वथा एव मे कृतघ्नदोषम् अपनय मद्गृहम् आगमनेन, अथवा अहमत्र अनशनात् प्राणत्यागं करिष्यामि। वानर आह, मूढ, किमहं लम्बकर्णो मूर्खः, यत् दृष्टापायोऽपि स्वयमेव तत्र आगत्य आत्मानं व्यापादयामि। आगतश्च गतश्चैव दृष्ट्वा सिंहपराक्रमम्, अकर्णः हृदयो मूर्खो यो गत्वा पुनरागतः। मकर आह, भद्र, सकोलम्बकर्णः कथं दृष्टापायोऽपि मृतः, तन्मे निवेद्यताम्। वानरः सिंहलम्बकर्णकथां कथयति। कस्मिंश्चित् वनोद्देशे करालकेसरो नाम सिंहः वसति स्म, तस्य च धूसरको नाम शृगालः सदैव अनुयायी परिचारकः अस्ति। अथ कदाचित् तस्य हस्तिना सह युध्यमानस्य शरीरे गुरुतराः प्रहाराः सञ्जाताः, यैः पदमेकमपि चलितुं न शक्नोति। तस्य अचलनाच्च धूसरकः क्षुत्क्षामकण्ठः अन्यस्मिन्नहनि तम् अवोचत्, स्वामिन्, बुभुक्षया पीडितोऽहं पदात् पदमपि चलितुं न शक्नोमि, तत् कथं ते शुश्रूषां करोमि। सिंह आह, भोः, गच्छ, अन्वेषय किञ्चित् सत्त्वं, येन इमाम् अवस्थां गतोऽपि व्यापादयामि। तदा कर्ण्य शृगालः अन्वेषयन् किञ्चित् समीपवर्तिनं ग्रामम् आसादितवान्।
तत्र लम्बकर्णो नाम गर्दभः तडागोपान्ते प्रविरलदूर्वाङ्कुरान् कृच्छ्रात् आस्वादयन् दृष्टः, ततश्च समीपवर्तिना भूत्वा तेन अभिहितः, माम नमस्कारोऽयं मदीयः सम्भाव्यताम्, चिरात् दृष्टोऽसि, तत् कथय, किमेवं दुर्बलतां गतः? स आह, भो भगिनीपुत्र, किं कथयामि, रजकः अतिनिर्दयः, अतिभारेण मां पीडयति, घासमुष्टिमपि न प्रयच्छति, केवलं दूर्वाङ्कुरान् धूलिमिश्रितान् भक्षयामि, तत् कुतो मे शरीरे पुष्टिः? शृगाल आह, मम यद्येवं तदस्ति मरकतसदृशषष्पप्रायः रमणीयतरः प्रदेशः, तत्रागत्य मया सह सुभाषितगोष्ठीसुखम् अनुभवन् तिष्ठ. लम्बकर्ण आह, भो भगिनीसुत युक्तमुक्तं भवता, परं वयं ग्राम्याः पशवः, अरण्यचारिणां वध्याः, तत् किं तेन भव्यप्रदेशेन? शृगाल आह, माम मैवं वद, मद्भुजपञ्जरपरिरक्षितः सः देशः, तन्नास्ति कस्यचित् अपरस्य तत्र प्रवेशः, परमनेन विधिना रजककदर्थिताः तत्र तिस्रः रासभ्यः अनाथाः सन्ति, ताश्च पुष्टिमापन्नाः यौवनोत्कटाः इदं मामूचुः, यदि त्वम् अस्माकं सत्यः मातुलः तदा किञ्चित् ग्रामान्तरं गत्वा अस्मद्योग्यं किञ्चित् पतिमानय, तदर्थे त्वामहं तत्र नयामि. अथ शृगालवचनानि श्रुत्वा कामपीडिताङ्गः लम्बकर्णः तम् अवोचत्, भद्र यद्येवं तदग्रे भव येन आगच्छामि, अथवा साध्विदमुच्यते. नामृतं न विषं किञ्चिदेकां मुक्त्वा नितम्बिनीं, यस्याः सङ्गेन जीव्येत म्रियेत च वियोगतः. तथानुष्ठिते शृगालेन सह गर्दभः सिंहान्तिकम् आगतः. सिंहोऽपि व्यथाकुलितः तं दृष्ट्वा यावत् समुत्तिष्ठति तावत् रासभः पलायितुम् आरब्धवान्. अथ तस्य पलायमानस्य सिंहेन तलप्रहारः दत्तः, स च मन्दभाग्यस्य व्यवसाय इव व्यर्थतां गतः. अत्रान्तरे शृगालः कोपाविष्टः तमुवाच, भोः किमेवं विधः प्रहारस्ते, यद्गर्दभोऽपि तव पुरतः बलाद् गच्छति, तत् कथं गजेन सह युद्धं करिष्यसि? तद्दृष्टं ते बलम्. अथ सिंह आह, भोः किमहं करोमि, मया न क्रमः सज्जीकृत आसीत्, अन्यथा गजोऽपि मत्क्रमाक्रान्तः न गच्छति. शृगाल आह, अहं पुनरपि एकवारं तवान्तिके तम् आनेष्यामि, परं त्वया सज्जीकृतक्रमेण स्थातव्यम्. सिंह आह, भद्र यो मां प्रत्यक्षं दृष्ट्वा गतः सः पुनः कथमत्र आगमिष्यति? शृगाल आह, किं तवानेन व्यापारेण, त्वं केवलं सज्जितक्रमः तिष्ठ. शृगालोऽपि यावत् रासभमार्गेण गच्छति तावत् तत्रैव स्थाने चरन् दृष्टः. अथ शृगालं दृष्ट्वा रासभः आह, भो भगिनीसुत शोभनस्थाने त्वया अहं नीतः, तत् कथय, किं तत्सत्त्वं यस्य अतिरौद्रवज्रसदृशप्रहारात् अहं मुक्तः? तत् श्रुत्वा प्रहसन् शृगाल आह, भद्र रासभी त्वाम् आयान्तं दृष्ट्वा सानुरागम् आलिङ्गितुं समुत्थित, त्वं च कातरत्वात् नष्टः, सा पुनर्न शक्ता त्वां विना स्थातुं, तया तु पलायमानस्य ते अवलम्बनार्थं हस्तः क्षिप्तः, न अन्यकारणेन. तदागच्छ,
सा त्वत्कृते प्रायोपवेशना उपविष्टा तिष्ठति। एतत् वदति यत् लम्बकर्णो यदि मे भर्ता न भवति तदहम् अग्नौ जले वा प्रविशामि, न पुनस्तस्य वियोगं सोढुं शक्नोमि इति। तत्प्रसादं कृत्वा तत्र आगम्यताम्, नो चेत् तव स्त्रीहत्या भविष्यति। अपरं भगवान् कामः तवोपरि कोपं करिष्यति। अथासौ तद्वचनं श्रद्धेयतया श्रुत्वा भूयोऽपि तेन सह प्रस्थितः अथवा साध्विदमुच्यते। जानन्नपि नरो दैवात् प्रकरोति विगर्हितं कर्म किं कस्य चिल्लोके गर्हितं रोचते कथम्। अत्रान्तरे सज्जितक्रमेण सिंहेन लम्बकर्णो व्यापादितः, ततस्तं हत्वा शृगालं रक्षकं निरूप्य स्वयं स्नानार्थं नद्यां गतः। शृगालेनापि लौल्यात् कर्णहृदयं भक्षितम्। अत्रान्तरे सिंहः यावत् स्नात्वा कृतदेवार्चनः समायाति तावत् कर्णहृदयरहितः रासभः तिष्ठति। तं दृष्ट्वा कोपपरीतात्मा सिंहः शृगालमाह, पाप किमिदम् अनुचितं कर्म समाचरितं यत् कर्णहृदयभक्षणेन अयम् उच्छिष्टतां नीतः। शृगालः सविनयम् आह, स्वामिन् मा मैवं वद, कर्णहृदयरहितः एव अयं रासभः आसीत्, येन इहागत्य त्वाम् अवलोक्य भूयोऽपि आगतः। अथ तद्वचनं श्रद्धेयं मत्वा सिंहः तेनैव सह संविभज्य निःशङ्कितमनाः तं भक्षितवान्। वानर आह, अतोऽहं ब्रवीमि आगतश्च गतश्चैव इति। तन्मूर्ख, कपटं कृतं त्वया परं युधिष्ठिरेण इव सत्यवचनेन विनाशितम् अथवा साध्विदमुच्यते। स्वार्थमुत्सृज्य योदम्भी सत्यं ब्रूते सुमन्दधीः, सस्वार्थाद् भ्रश्यते नूनं युधिष्ठिर इवापरः। मकर आह, कथमेतत्? वानरः युधिष्ठिरकुम्भकारकथां कथयति। कस्मिंश्चित् अधिष्ठाने कोऽपि कुम्भकारः वसति स्म, सः कदाचित् प्रमादात् अर्धभग्नघटकर्परतीक्ष्णाग्रस्य उपरि महता वेगेन धावन् पतितः। ततः कर्परकोट्या पाटितललाटः रुधिरप्लाविततनुः कष्टेन उत्थाय स्वाश्रयं गतः। ततश्च अपथ्यसेवनात् तस्य प्रहारः करालतां गतः, कष्टेन च नीरोगतां नीतः। अथ कदाचित् दुर्भिक्षपीडिते देशे सः कुम्भकारः कैश्चित् राजसेवकैः सह देशान्तरं गत्वा कस्यापि राज्ञः सेवकः बभूव। सः च राजा तस्य ललाटे विकरालं प्रहारक्षतं दृष्ट्वा चिन्तयामास, वीरः पुरुषः कश्चिदयं, नूनं तेन ललाटपट्टे सम्मुखप्रहारः, अतः तं सम्मानादिभिः सर्वेषां राजपुत्राणां मध्ये विशेषप्रसादेन पश्यति स्म। तेऽपि राजपुत्राः तस्य तं प्रसादातिरेकं पश्यन्तः परमीर्ष्या धर्मं वहन्तः राजभयात् न किञ्चित् ऊचुः। अथ अन्यस्मिन् अहनि तस्य भूपतेः विग्रहे समुपस्थिते वीरसम्भावनायां क्रियमाणायां सः कुम्भकारः भूपतिना निर्जने पृष्टः, भो राजपुत्र, किं ते नाम, का च जातिः, कस्मिन् सङ्ग्रामे प्रहारोऽयं ते ललाटे लग्नः? सः आह, देव, नायं शस्त्रप्रहारः, युधिष्ठिरः नाम
कुलालः अहं जात्या मद्गेः अनेककर्पराः आसन् अथ कदाचित् मद्यपानं कृत्वा निर्गतः प्रधावन् कर्परोपरि पतितः ततश्च प्रहारोऽयं विकरालतां गतः तदाकर्ण्य राजा सव्रीडम् आह अहो वञ्चितोऽहं राजपुत्रानुकारिणा अनेन कुलालेन तद्दीयतां द्राक् एतस्य चन्द्रार्धः तथानुष्ठिते कुम्भकार आह देव मैवं कुरु पश्य मे रणे हस्तलाघवं राजा प्राह भोः सर्वगुणसम्पन्नो भवान् तथापि गम्यताम् उक्तञ्च शूरोऽसि कृतविद्योऽसि दर्शनीयोऽसि पुत्रक यस्मिन् कुले त्वमुत्पन्नः गजस्तत्र न हन्यते कुलाल आह कथमेतत् राजा सिंहशृगालपुत्रकथां कथयति कस्मिंश्चित् वनोद्देशे सिंहदम्पती वसतः स्म अथ सिंही पुत्रद्वयं प्रसूतवती सिंहोऽपि नित्यमेव मृगान् व्यापाद्य सिंह्यै ददाति अथ अन्यस्मिन् अहनीतेन किमपि नासाधितं वने भ्रमतः तस्य रविरस्तं गतः अथ तेन स्वगृहम् आगच्छता शृगालशिशुः प्राप्तः स च बालकः अयमिति अवधार्य सिंह्यै जीवन्तमेव समर्पितवान् ततः सिंह्या अभिहितं भोः कान्ता त्वया नीतं किञ्चिदस्माकं भोजनं सिंह आह प्रिये मया अद्य एनं शृगालशिशुं परित्यज्य न किञ्चित् सत्त्वम् आसादितं स च मया बालोऽयमिति मत्वा न व्यापादितः विशेषात् स्वजातीयश्च उक्तञ्च स्त्रीविप्रलिङ्गिबालेषु प्रहर्तव्यं न कर्हिचित् प्राणत्यागेऽपि सञ्जाते विश्वस्तेषु विशेषतः इदानीं त्वमेव भक्षयित्वा पथ्यं कुरु सा प्राह भोः कान्ता त्वया बालकोऽयमिति विचिन्त्य न हतः तत्कथमेनमहं स्वोदरात्ते विनश्यामि उक्तञ्च अकृत्यं नैव कर्तव्यं प्राणत्यागेऽप्युपस्थिते न च कृत्यं परित्याज्यमीष धर्मः सनातनः तस्मात् ममायं तृतीयः पुत्रः भविष्यति इत्युक्त्वा तमपि स्वस्तनक्षीरेण परां पुष्टिमनयत् एवं ते त्रयोपि शिशवः परस्परं अज्ञातजातिविशेषाः एकाचारविहाराः बाल्यसमयं निर्वाहयन्ति स्म अथ कदाचित् वने भ्रमन् अरण्यगजः तत्र समायातः तं दृष्ट्वा तौ सिंहसुतौ द्वावपि कुपिताननौ तं प्रति प्रचलितौ यावत् तावत् तेन शृगालसुतेन अभिहितम् अहो गजोऽयं युष्मत्कुलशत्रुः तन्न गन्तव्यमेतस्य अभिमुखम् एवम् उक्त्वा गृहं प्रति प्रधावितः तावपि ज्येष्ठबान्धवस्य पलायनात् निरुत्साहतां गतौ साद्विधमुच्यते एकेनापि सुधीरेण सोत्साहेन रणं प्रति सोत्साहं जायते सैन्यं भग्ने भङ्गमवाप्नुयात् तथा च अत एव हि वाञ्छन्ति भूपा योद्धान् महाबलान् शूरान् वीरान् कृतोत्साहान् वर्जयन्ति च कातरान् अथ तौ द्वावपि भ्रातरौ गृहं प्राप्य पित्रोः अग्रतः विहसन्तौ ज्येष्ठभ्रातृचेष्टितम् ऊचतुः यतायं गजं दृष्ट्वा दूरतोऽपि प्रणष्टः इति सोऽपि तदाकर्ण्य कोपाविष्टमनाः ताम्रलोचनः त्रिशिखां भ्रुकुटिं कृत्वा तौ निर्भर्त्सयन् पुरुषतरवचनान् उवाच ततः सिंह्या एकान्ते नीत्वा प्रबोधितः असौ वत्सा मैवं कदाचित् जल्प भवदीय लघुभ्रातरौ एतौ
अथासौ सान्त्ववचनेन प्रभूततर कोपाविष्टः तामपि उवाच किमहमेतेभ्यां शौर्येण रूपेण विद्याभ्यासेन कौशलेन वा हीनः येन मामुपहसतः तन्मया अवश्यमेतौ व्यापादनीयौ तदाकर्ण्य सिंहितस्य जीवितम् इच्छन्ति अन्तर्विहस्य प्राह शूरोऽसि कृतविद्योऽसि दर्शनीयोऽसि पुत्रक यस्मिन् कुले त्वमुत्पन्नः गजस्तत्र न हन्यते तत् सम्यक् शृणुवत्स त्वं शृगालीसुतः कृपया मया स्वस्तनक्षीरेण पुष्टिं नीतः तद्यावदेतौ मत्पुत्रौ शिशुवत् त्वां शृगालं न जानीतः तावद्रुततरं गत्वा स्वजातीयानां मध्ये मिलितः भव नो चेत् आभ्यां हतः मृत्युपथं समेष्यसि सोऽपि तद्वचनं श्रुत्वा भयव्याकुलमनाः शनैः शनैः अपसृत्य स्वजात्या मिलितः राजा अब्रवीत् तस्मात् त्वमपि यावदेते राजपुत्राः त्वं कुलालं न जानन्ति तावत् द्रुततरम् अपसर नो चेत् एतेषां सकाशात् विडम्बनां प्राप्य मरिष्यसि कुलालः तदा कर्ण्य सत्वरं प्रनष्टः